उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपि ता जगाथवाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितः कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीं येणीदृशं परं दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत्सुन्दरयमुनातटान्तवीथीषु गोपीजनोत्तरीयैः आपादितसंस्तरोऽन्यशीदस्त्वं सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली च कृषेः वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशस्वान्तानां कान्तसुभ्रुवामददाः कन्दलितघर्मलेशं कुन्दं मृदुस्मेरवक्त्रपाथोजं नन्दसुत त्वां त्रिजगः सुन्दरं उपगुह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदं राधातुङ्गपयोधरसाधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।